श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे अष्टाविंशः सर्गः। इन्द्रजित् जयन्तयुद्धम्। सुमालिनं हतं दृष्ट्वा वसुना भस्मसात्कृतं स्वसैन्यं विद्रुतं चापि लक्षयित्वार्दितं सुरैः। ततः स बलवान् क्रुद्धः रावणस्य सुतस्तदा निवर्त्य राक्षसान् सर्वान् मेघनादो व्यवस्थितः। सुरथेनाग्निवर्णेन कामगेन महारथः अभिदुद्रावसेनां तां वनान्यग्निरिवज्वलन्। ततः प्रविशतस्तस्य विविधायुधधारिणः विदद्रुवुर्दिशः सर्वाः दर्शनादेव देवताः। न बभूव तदा कश्चित् युयुत्सोरस्य सम्मुखे सर्वान् आविध्य वित्रस्तान्। ततः शक्रोऽब्रवीत् सुरान् न भेतव्यं न गन्तव्यं निवर्तध्वं रणे सुराः। येष गच्छति पुत्रो मे युद्धार्थम् अपराजितः। ततः शक्रसुतो देवः जयन्त इति विश्रुतः रथेनाद्भुतकल्पेन सङ्ग्रामे सोऽभ्यवर्तत। ततस्ते त्रिदशाः सर्वे परिवार्य शचीसुतं रावणस्य सुतं युद्धे समासाद्य प्रजघ्निरे। तेषां युद्धं समभवत् सदृशं देवरक्षसां महेन्द्रस्य च पुत्रस्य राक्षसेन्द्रसुतस्य च। ततो मातलिपुत्रे तु गोमुखे राक्षसात्मजः सारथौ पातयामास शरान् कनकभूषणान्। शचीसुतश्चापि तथा जयन्तस्तस्य सारथिं तं चापि रावणिः क्रुद्धः समन्तात् प्रत्यविध्यत। स हि क्रोधसमाविष्टः बली विस्फारिते क्षणः रावणिः शक्रतनयं शरवर्षैरवाकिरत्। ततो नानाप्रहरणान् सितधारान् सहस्रशः पातयामास संक्रुद्धः सुरसैन्येषु रावणिः। शतघ्नीमुसलप्रासगदा खड्गपरश्वथान् महान्तिगिरिशृङ्गाणि पातयामास रावणिः। ततः प्रव्यथिता लोकाः संजग्ने च तमो महत् तस्य रावणपुत्रस्य शत्रुसैन्यानि निघ्नतः। ततस्तद्दैवतबलं समन्तात् तं शचीसुतं बहुप्रकारमस्वस्थम् अभवच्छरपीडितम्। नाभ्यजानन्त चान्योन्यं रक्षो वा देवताथवा तत्र तत्र विपर्यस्तं समन्तात् परिधावता।
देवा देवान्निजघ्नुस्ते राक्षसा राक्षसांस्तथा सम्मूढास्तमसाच्छन्नाः व्यद्रवन्नपरे तदा ये तस्मिन्नन्तरे वीरः पुलोमा नाम वीर्यवान् दैत्येन्द्रस्तेन सङ्गृह्य शचीपुत्रोपवाहितः सङ्गृह्य तं तु दौहित्रं प्रविष्टः सागरं तदा आर्यकः सहितस्यासीत् पुलोमा येन सा शची ज्ञात्वा प्रणाशं तु तदा जयन्तस्याथ देवताः अप्रहृष्टास्ततः सर्वाः व्यथिताः सम्प्रदुद्रुः रावणिस्त्वथ संक्रुद्धः बलैः परिवृतः स्वकैः अभ्यधावत देवांस्तान् मुमोच च महास्वनम् दृष्ट्वा प्रणाशं पुत्रस्य देवतेषु च विद्रुतं मातलिं चाह देवेशः रथः समुपनीयताम् स तु दिव्यो महाभीमः सज्ज एव महारथः उपस्थितो मातलिना वाह्यमानो महाजवः ततो मेघारथे तस्मिन् तटिद्वन्तो महाबलाः अग्रतो वायुचपलाः नेदुः परमनिस्वनाः नानावाद्यानि वाद्यन्तः गन्धर्वाश्च समाहिताः ननृतुश्चाप्सरः सङ्घाः निर्याते त्रिदशेश्वरे रुद्रैर्वसुभिरादित्यैः साध्यैश्च समरुद्गणैः वृतो नानाप्रहरणैः निर्ययौ त्रिदशाधिपः निर्गच्छतस्तु शक्रस्य परुषं पवनो ववौ भास्करो निष्प्रभश्चासीत् महोल्काश्च प्रपेदिरे ये तस्मिन्नन्तरे वीरः दशग्रीवः प्रतापवान् आरुरोह रथं दिव्यं निर्मितं विश्वकर्मणा पन्नगैस्तु महाभोगैः वेष्टितं रोमहर्षणैः तेषां निःश्वासवातेन प्रदीप्तमिव संयुगे दैत्यैर्निशाचरैश्चैव सरथः परिवारितः समराभिमुखो दैत्यः महेन्द्रं सोऽभ्यवर्तत पुत्रं तं वारयित्वा तु स्वयमेव व्यवस्थितः सोऽपि युद्धाद्विनिष्क्रम्य रावणिः समुपाविशत् ततो युद्धं प्रवृत्तं तु सुराणां राक्षसैः सह शस्त्राणि वर्षतां घोरं मेघानामिव संयुगे कुम्भकर्णस्तु दुष्टात्मा नानाप्रहरणोद्यतः नाज्ञायत तदा युद्धे सह केनाप्ययुध्यत दन्तैर्भुजाभ्यां पद्भ्यां च शक्तितोमरसायकैः येन केनैव संरब्धः ताडयामास वै सुरान्
ततो रुद्रैर्महाघोरैः संगम्याथ निशाचरः प्रयुद्धस्तैश्च संग्रामे क्षतः शस्त्रैर्निरन्तरम् बभौ शस्त्राचिततनुः कुम्भकर्णः क्षरन्नश्रुको विद्युत्स्तनितनिर्घोषः धारावानिवतो यदः ततस्तद्राक्षसं सैन्यं प्रयुद्धं समरुद्गणैः रणे विद्रावितं सर्वं नानाप्रहरणैः सितैः केचिद्विनिहताः क्रुद्धाः चेष्टन्ति स्म महीतले वाहनेष्ववसक्ताश्च स्थिता एवापरे रणे रथान् नागान् खरान् उष्ट्रान् पन्नगान् स्तुरगान् रणे सिंसुमारान् वराहांश्च पिशाचवदनांस्तथा तान् समालिङ्ग्य बाहुभ्यां विष्टब्धाः केचिदुच्छ्रिताः देवैस्तु शस्त्रसम्भिन्नाः मम्रिरे च निशाचराः चित्रकर्मैवा भाति स तेषां रणसम्प्लवः निहतानां प्रमत्तानां राक्षसानां महीतले शोणितोदकनिष्यन्दा कङ्कगृध्रसमाकुला प्रवृत्ता संयुगमुखे शस्त्रग्राहवती नदी एतस्मिन्नन्तरे क्रुद्धः दशग्रीवः प्रतापवान् निरीक्ष्य तद्बलं कृत्स्नं दैवतैर्विनिपातितम् सतं प्रतिविगाह्याशु प्रवृद्धं सैन्यसागरं त्रिदशान् समरे निघ्नन् शक्रमेवाभ्यवर्तत आगाच्छक्रो महच्चापं विस्फार्य सुमहास्वनं तस्य विस्फारघोषेण स्वनन्ति स्म दिशो दश तद्विकृष्य महच्चापम् इन्द्रो रावणमूर्धने निपातयामास शरान् पावकादित्यवर्चसः तथैव च महाबाहुः दशग्रीवो व्यवस्थितः शक्रं कार्मुकविभ्रष्टैः शरवर्षैरवाकिरत् प्रयुध्यतो रथतयोः बाणवर्षैः समन्ततः न ज्ञायते तदा किञ्चित् सर्वं हि तमसावृतम् इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 28 सर्गः।